గోవింద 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 శ్రీ గురుభ్యో నమః. హరి ఓం. అయజ్ఞో వై వా ఏషః ఏషయః యో సామా అసామాగ్నే అగ్న ఆయాహి యాహి వీతయే వీతయ ఇతి ఇత్యాహ ఆహరచంతరస్య రథంతరస్యైషః రథంతరస్యేతి రథంతరస్య ఏష వర్ణః వర్ణస్తం తంత్వా సమిద్భిః సమిద్భిరంగిరః సమిద్భిరితి సమిద్భిః అంగిర ఇతి ఇత్యాహ ఆహ వామదేవ్యస్య వామదేవ్యస్యైషః వామదేవ్యస్యేతి వామదేవ్యస్య ఏష వర్ణః వర్ణో బృహత్ బృహదగ్నే అగ్నే సువీర్యం సువీర్యమితి సువీర్యమితి సువీర్యం ఇత్యాహ ఆహ బృహతః బృహత ఏషః ఏష వర్ణః వర్ణో యత్ యదేతం ఏతం త్రిచం త్రిచమన్వాహ అన్వాహ యజ్ఞం అన్వాహేత్యను ఆహ యజ్ఞమేవ ఏవ తత్ తత్సామన్వంతం సామన్వంతం కరోతి సామన్వంతమితి సామన్వంతం కరోత్యగ్నిః అగ్నిరముష్మిన్ అముష్మిల్లోకే లోక ఆసీత్ ఆసీదాదిత్యః ఆదిత్యోస్మిన్ అస్మిన్ తౌ తావిమౌ ఇమౌ లోకౌ లోకావశాంతౌ అశాంతావాస్తాం ఆస్తాంతే తే దేవాః దేవా అబ్రువన్ అబ్రువన్నా ఏత ఇతేమౌ ఇమౌ విపరి పర్యూహామ ఊహామేతి ఇత్యగ్నే అగ్న ఆయాహి యాహి వీతయే వీతయ ఇతి ఇత్యస్మిన్ అస్మిన్ లోకే లోకేऽగ్నిం అగ్నిమదధుః అదధుర్బృహత్ బృహదగ్నే అగ్నే సువీర్యం సువీర్యమితి సువీర్యమితి సువీర్యం ఇత్యముష్మిన్ అముష్మిన్ లోకే లోక ఆదిత్యం ఆదిత్యం తతః తతో వై వా ఇమౌ ఇమౌ లోకౌ లోకావశామ్యతాం అశామ్యతాం యత్ యదేవం ఏవమన్వాహ అన్వాహానయోః అన్వాహేత్యను ఆహ అనయోర్లోకయోః లోకయోః శాంత్యై శాంత్యై శామ్యతః శామ్యతోస్మై అస్మా ఇమౌ ఇమౌ లోకౌ లోకౌ యః య ఏవం ఏవం వేద వేద పంచదశ పంచదశ సామిధేనీః పంచదశేతి పంచదశ సామిధేనీరను సామిధేనీరితి సామిధేనీః అన్వాహ ఆహ పంచదశ పంచదశ వై పంచదశేతి పంచదశ వా అర్ధమాసస్య అర్ధమాసస్య రాత్రయః అర్ధమాసస్యేత్యర్ధమాసస్య
रात्रयोऽर्धमासशः अर्धमासशः संवत्सरः अर्धमासश इत्यर्धमासशः संवत्सर आप्यते संवत्सर इति संवत्सरः आप्यते तासां त्रीणि च शतानि षष्टिः षष्टिश्च चाक्षराणि अक्षराणि तावतीः संवत्सरस्य रात्रयः संवत्सरस्येति संवत्सरस्य रात्रयोऽक्षरशः अक्षरश एव अक्षरश इत्यक्षरशः एव संवत्सरमाप्नोति संवत्सरमिति संवत्सरम् आप्नोति नृमेधः नृमेधश्च नृमेध इति नृमेधः च परुच्छेपश्च च ब्रह्मवाद्यमवदेताम् ब्रह्मवाद्यमिति ब्रह्मवाद्यम् अवदेतामस्मिन् दारावार्द्रे अग्निम् जनयाव यतरो नौ ब्रह्मीयानिति इति नृमेधः नृमेध इति नृमेधः अवदत्सः स धूममजनयत् अवदत्सः सोऽग्निम् अजनयदृषे ऋष इत्यब्रवीद्यत् यत्समावद्विद्वकथा त्वमग्निमजीजनः अजीजनो नाहमिति इति सामिधेनीनामिति सामिधेनीनाम् एवाहं वर्णं वेदेति इत्यब्रवीद्यत् घृतवदिति घृतवत् पदमनूच्यते सः अनूच्यत इत्यनूच्यते स आसां वर्णस्तम् त्वा समिद्भिरङ्गिरः समिद्भिरिति समिद्भिः अंगिर इति इत्याह आह सामिधेनीष्वेव सामिधेनीष्विति सामिधेनीषु एव तज्ज्योतिः जनयति स्त्रियस्तेन यदृचः ऋचस्त्रियः स्त्रियस्तेन तेन यद्गायत्र्यः गायत्र्यस्त्रियः स्त्रियस्तेन तेन यत्सामिधेन्यः सामिधेन्यो वृषण्वती सामिधेन्य इति सामिधेन्यः वृषण्वती मनो वृषण्वतीमिति वृषण्वतीम् अन्वाह आहतेन तेन पुग्गस्वतीस्तेन तेन सेन्द्राः सेन्द्रास्तेन
सेन्द्रा इति स इन्द्राः तेन मिथुनाः मिथुना अग्निः अग्निर्देवानां देवानां दूतः दूत आसीत् आसीदुशना उशना काव्यः काव्योऽसुराणाम् असुराणां तौ तौ प्रजापतिं प्रश्न्यम् प्रजापतिमिति प्रजापतिं प्रश्न्यमैताम् ऐतागुंसः स प्रजापतिः प्रजापतिरग्निम् प्रजापतिरिति प्रजापतिः अग्निम् दूतम् दूतम् वृणीमहे वृणीमः इति अभिपर्यावर्तत पर्यावर्तत ततः पर्यावर्ततेति परि आवर्तत ततो देवाः देवा अभवन् पराः परासुराः असुरा यस्यैवम् एवं विदुषः विदुषोऽग्निम् अग्निम् दूतम् वृणीमहे वृणीमः इति इत्यन्वाह अन्वाह भवति अन्वाहेत्यनु आह भवत्यात्मना आत्मना परा अस्य भ्रातृव्यः भ्रातृव्यो भवति अध्वरवती मनो अध्वरवतीमित्यध्वरवतीम् अन्वाह आह भ्रातृव्यमेव एतया ध्वरति शोचिष्केशः शोचिष्केशस्तम् शोचिष्केश इति शोचिः केशः तमीमहे ईमः इति इत्याह आह पवित्रमेव यजमानमेव एतया पवयति समिद्धो अग्ने समिद्ध इति समिद्धः अग्न आहुतेति आहुतेत्याहुत इत्याह आह परिधिमेव परिधिमिति परिधिम् एतम् परिदधाति दधात्यस्कन्दाय अस्कन्दाय यदतः अत ऊर्ध्वमभ्यादध्याद्यथा आदध्याद् यथा बहिः परिधिः स्कन्दति बहिः परिधीति बहिः परिधि स्कन्दति तादृगेव तत्रयः त्रयो वै वा अग्नयो हव्यवाहनो देवानाम् हव्यवाहन इति हव्यवाहनः देवानाम् कव्यवाहनः पितॄणाम् कव्यवाहन इति कव्यवाहनः पितॄणागम् सह रक्षासुराणाम् सह रक्षा इति सह रक्षाः असुराणाम् ते त एतर्ह्या शगुंसन्ते माम् वरिष्यते मामिति इति वृणीध्वम्
वृणीध्वगम् हव्यवाहनम् हव्यवाहनमिति हव्यवाहनमिति हव्यवाहनम् इत्याह आह यः य एव देवानां तं वृणीते वृणीत आर्षेयम् वृणीते वृणीते बन्धोरेव नैति एत्यथो अथो सन्तत्यै अथो इत्यथो सन्तत्यै परस्तात् सन्तत्या इति सन्तत्यै परस्तादर्वाचः अर्वाचो वृणीते तस्मात् परस्तादर्वाञ्चः अर्वाञ्चो मनुष्यान् पितरो नो प्रपिपते पिपत इति पिपते अग्ने महागुम् असीति इत्याह आह महान् हि ह्येषः एष यदग्निः ब्राह्मणेति इत्याह आह ब्राह्मणो हि ह्येषः एष भारतेति इत्याह आहैषः एष हि देवेभ्यो हव्यम् भरति देवेद्ध इति देव इद्धः इत्याह आह देवा हि एतमैन्धत मन्विद्ध इति मनु इद्धः इत्याह आह मनुर्हि एतमुत्तरः उत्तरो देवेभ्यः उत्तर इत्युत्तरः देवेभ्य ऐन्ध ऋषिष्टुत इति ऋषिष्टुत इत्यऋषिस्तुतः इत्याह आह ऋषयो हि एतमस्तुवन् विप्रानुमदितः विप्रानुमदित इति विप्र अनुमदितः इत्याह आह विप्राहि येते यच्छुश्रुवागुंसः कविशस्त इति कविशस्तः इत्याह आह कवयो हि येते यच्छुश्रुवागुंसः शुश्रुवागुंसो ब्रह्मसगुंसित इति ब्रह्मसगुंसितः इत्याह आह ब्रह्मसगुंसितो हि ब्रह्मसगुंसित इति ब्रह्मसगुंसितः ह्येषः एष घृताहवनः घृताहवन इति घृत आहवनः इत्याह आह घृताहुतिरिति घृत आहुतिः ह्यस्य अस्य प्रियतमा प्रणीः प्रियतमेति प्रियतमा प्रणीरिति प्रणीः यज्ञानामिति इत्याह आह प्रणीः
प्रणीर्हि प्रणीरिति प्रणीः ह्येषः एष यज्ञानागुं रथीः रथीरध्वराणाम् अध्वराणामिति इत्याह आहैषः एष हि देवरथः देवरथो तूर्तः देवरथ इति देवरथः अतूर्तो होता होतेति इत्याह आहन न हि ह्येतम् एतङ्कः कश्चन चन तरति तरति तूर्णिः तूर्णिर्हव्यवाड् हव्यवाडिति हव्यवाडिति हव्यवाड् इत्याह आह सर्वम् सर्वगं हि येषः एष तरति तरत्यास्पात्रम् आस्पात्रम् जुहुः जुहुर्देवानाम् देवानामिति इत्याह आह जुहुः जुहुर्हि ह्येषः एष देवानाम् देवानाम् चमसः चमसो देवपानः देवपान इति देवपानः इत्याह आह चमसः चमसो हि ह्येषः एष देवपानः देवपानो रान् देवपान इति देवपानः अरागुम् इवाग्ने अग्ने नेमिः नेमिर्देवान् देवाग्स्वम् तम् परिभूः परिभूरसि परिभूरिति परिभूः असीति इत्याह आह देवान् देवान् हि ह्येषः एष परिभूः परिभूर्यत् परिभूरिति परिभूः यद्ब्रूयात् ब्रूयादा आवह वह देवान् देवान् देवयते देवयते यजमानाय देवयत इति देवयते यजमानायेति इति भ्रातव्यम् भ्रातव्यमस्मै अस्मै जनयेत् जनयेदा आवह वह देवान् देवान् यजमानाय यजमानायेति इत्याह आह यजमानम् यजमानमेव देवैतेन एतेन वर्धयति वर्धयत्यग्निम् अग्निमग्ने अग्न आवह वह सोमम् सोममा आवह वहेति इत्याह आह देवताः देवता एव तत् तद्यथा पूर्वम् यथा पूर्वमिति यथा पूर्वम् उपह्वयते ह्वयत आच चाग्ने अग्ने देवान् वह सुयजा च सुयजेति सुयजा च यज जातवेदः जातवेद इति जातवेदः इत्याह आहाग्निम् अग्निमेव एव तत् तत्सम् सज्ञिष्यति श्यति सः सोऽस्य अस्य सगुंषितः सगुंषितो देवेभ्यः सगुंषित इति संशितः देवेभ्यो हव्यम् वहति वहत्यग्निः अग्निर्होता होतेति इत्याह आहाग्निः अग्निर्वै देवानाम्
देवानागुं होता होता यः य एव देवानागुं होता होता तं वृणीते स्मः स्मो वयमिति इत्याह आत्मानमेव एव सत्त्वं गमयति सत्त्वमिति सत् त्वं गमयति साधु ते यजमान देवता देवतेति इत्याह आशिषमेव आशिषमित्याशिषम् एतामा आशास्ते शास्ते ब्रूयाद्यः योऽग्निम् अग्निगुं होतारमवृथा इति इत्यग्निना अग्निनो भयतः उभयतो यजमानं परिगृह्णीयात् प्रमायुकः प्रमायुक इति प्रमायुकः यजमानदेवत्या वै यजमानदेवत्येति यजमानदेवत्या वै जुहुर्भ्रातृव्यदेवत्या भ्रातृव्यदेवत्येति भ्रातृव्यदेवत्या उपभृदित्युपभृत् यद्वे इति इव ब्रूयात् भ्रातृव्यमस्मै जनयेत् घृतवतीमिति घृतवतीम् अध्वर्यो अध्वर्यो इत्यध्वर्यो सृचमा आस्यस्वेति इत्याह यजमानमेव एवैतेन वर्धयति देवायुवमिति देवायुवम् इत्याह देवान् हि येषावति अवति विश्ववारामिति विश्ववाराम् इत्याह विश्वगुं हि येषावति अवतीडामहै देवागुम् ईडेन्यान् नमस्यान् यजाम यज्ञियानिति इत्याह मनुष्या वै वा ईडेन्याः पितरो नमस्या देवा यज्ञिया देवता एव तद्यथा भागम् यथा भागमिति यथा भागम् यजति त्रिचाननो अनुब्रूयात् राजन्यस्य त्रयो वै वा अन्ये राजन्यात् पुरुषा ब्राह्मणः
ब्राह्मणो वैश्यः वैश्यः शूद्रः शूद्रस्तान् तानेव एवास्मै अस्मा अनुकान् करोति अनुकानित्यनुकान् करोति पंचदशानु पंचदशेति पंचदश अनुब्रूयात् ब्रूयाद्राजन्यस्य पंचदशः पंचदशो वै पंचदश इति पंचदशः वै राजन्यः राजन्यस्वे स्व एव एवैनम् येनग्यस्तोमे प्रतिष्ठापयति स्थापयति त्रिष्टुभा परिदध्यात् दध्यादिन्द्रियम् इन्द्रियम् वै त्रिष्टुगिन्द्रियकामः इन्द्रियकामः खलु इन्द्रियकामगितीन्द्रियकामः खलु वै राजन्यः राजन्यो यजते त्रिष्टुभैव एवास्मै अस्मा इन्द्रियम् परिगृह्णाति यदि कामयेत ब्रह्मवर्चसमस्तु ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अस्त्विति इति गायत्र्या परिदध्यात् ब्रह्मवर्चसम् वै ब्रह्मवर्चसमिति ब्रह्मवर्चसम् वै गायत्री ब्रह्मवर्चसमेव ब्रह्मवर्चसमिति ब्रह्मवर्चसम् एव भवति सप्तदशानु सप्तदशेति सप्तदश अनुब्रूयात् वैश्यस्य सप्तदशो वै सप्तदश इति सप्तदशः वै वैश्यस्वे स्व एव एवैनम् येनग्यस्तोमे प्रतिष्ठापयति स्थापयति जगत्या परिदध्यात् जागता वै पशवः पशुकामः खलु पशुकामगिति पशुकामः खलु वै वैश्यो यजते जगत्यैव अस्मै पशून् परिगृह्णाति एकविंशतिमनु एकविंशतिमित्येकविंशतिम् अनुब्रूयात् प्रतिष्ठाकामस्यैकविंशः प्रतिष्ठाकामस्येति प्रतिष्ठाकामस्य एकविंशस्तोमानाम् एकविंश इत्येकविंशः स्तोमानाम् प्रतिष्ठित्यै प्रतिष्ठेति प्रतिष्ठित्यै चतुर्विंशतिम् प्रतिष्ठित्या इति प्रतिष्ठित्यै चतुर्विंशतिमनु चतुर्विंशतिमिति चतुर्विंशतिम् अनुब्रूयात् ब्रह्मवर्चसकामस्य चतुर्विंशत्यक्षरा ब्रह्मवर्चसकामस्येति ब्रह्मवर्चसकामस्य चतुर्विंशत्यक्षरा गायत्री
चतुर्विंशत्यक्षरेति चतुर्विंशति अक्षरा गायत्री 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 ब्रह्मवर्चसम् ब्रह्मवर्चसम् गायत्र्या ब्रह्मवर्चसमिति ब्रह्म वर्चसम् गायत्र्यैव एवास्मै अस्मै ब्रह्मवर्चसम् ब्रह्मवर्चसमव ब्रह्मवर्चसमिति ब्रह्म वर्चसम् अवरुन्धे रुन्धे त्रिगुंशतम् त्रिगुंशतमनो अनब्रूयात् ब्रूयादन्नकामस्य अन्नकामस्य त्रिगुंशदक्षरा अन्नकामस्येत्यन्नकामस्य त्रिगुंशदक्षरा विराट् त्रिगुंशदक्षरेति त्रिगुंशत् अक्षरा विराडन्नम् विराडिति विराट् अन्नम् विराट् विराट् विराजा विराडिति विराट् विराजैव विराजेति विराजा एवास्मै अस्मा अन्नाद्यम् अन्नाद्यमव अन्नाद्यमित्यन्न अद्यम् अवरुन्धे रुन्धे द्वात्रिगुंशतम् द्वात्रिगुंशतमनो अनुब्रूयात् ब्रूयात् प्रतिष्ठाकामस्य प्रतिष्ठाकामस्य द्वात्रिगुंशदक्षरा प्रतिष्ठाकामस्येति प्रतिष्ठाकामस्य द्वात्रिगुंशदक्षरानुष्टुके द्वात्रिगुंशदक्षरेति द्वात्रिगुंशत् अक्षरा अनुष्टुकनुष्टुपे अनुष्टुकीत्यनुस्तुके अनुष्टुप्छन्दसाम् अनुष्टुपीत्यनुस्तुपे छन्दसाम् प्रतिष्ठा प्रतिष्ठा प्रतिष्ठित्यै प्रतिष्ठेति प्रतिष्ठा प्रतिष्ठित्यै षत्रिगुंशतम् प्रतिष्ठित्या इति प्रतिष्ठित्यै षत्रिगुंशतमनो षत्रिगुंशतमिति षट् त्रिगुंशतम् अनुब्रूयात् ब्रूयात् पशुकामस्य पशुकामस्य षत्रिगुंशदक्षरा पशुकामस्येति पशुकामस्य षत्रिगुंशदक्षरा बृहती षत्रिगुंशदक्षरेति षत्रिगुंशत् अक्षरा बृहती बार्हताः बार्हताः पशवः पशवो बृहत्या बृहत्यैव एवास्मै अस्मै पशून् पशूनव अवरुन्धे रुन्धे चतुश्चत्वारिगुंशतम् चतुश्चत्वारिगुंशतमनो चतुश्चत्वारिगुंशतमिति चतुः चत्वारिगुंशतम् अनुब्रूयात् ब्रूयादिन्द्रियकामस्य इन्द्रियकामस्य चतुश्चत्वारिगुंशदक्षरा इन्द्रियकामस्येति इन्द्रियकामस्य चतुश्चत्वारिगुंशदक्षरा त्रिष्टुक् चतुश्चत्वारिगुंशदक्षरेति चतुश्चत्वारिगुंशत् अक्षरा त्रिष्टुकिन्द्रियम् इन्द्रियम् त्रिष्टुप् त्रिष्टुप् त्रिष्टुभा त्रिष्टुभैव एवास्मै अस्मा इन्द्रियम् इन्द्रियमव अवरुन्धे रुन्धेष्टाचत्वारिगुंशतम् अष्टाचत्वारिगुंशतमनो अष्टाचत्वारिगुंशतमित्यष्टा चत्वारिगुंशतम् अनुब्रूयात् ब्रूयात् पशुकामस्य पशुकामस्याष्टाचत्वारिगुंशदक्षरा पशुकामस्येति पशुकामस्य अष्टाचत्वारिगुंशदक्षरा जगति अष्टाचत्वारिगुंशदक्षरेत्यष्टाचत्वारिगुंशत् अक्षरा जगति जागताः जागताः पशवः पशवो जगत्या जगत्यैव एवास्मै अस्मै पशून्
पशूनव अवरुन्धे रुन्धे सर्वाणि सर्वाणि छन्दागुंसि छन्दागस्य न अनुब्रूयात् ब्रूयात् बहुयाजिनः बहुयाजिनः सर्वाणि बहुयाजिन इति बहुयाजिनः सर्वाणि वै वा एतस्य छन्दागुंसि छन्दागस्य अवरुद्धानि अवरुद्धानि यः अवरुद्धानीत्यवरुद्धानि यो बहुयाजी बहुयाज्यपरिमितम् बहुयाजीति बहुयाजी अपरिमितमनु अपरिमितमित्यपरिमितम् अनुब्रूयात् ब्रूयादपरिमितस्य अपरिमितस्यावरुद्ध्यै अपरिमितस्येत्यपरिमितस्य अवरुद्ध्या इत्यवरुद्ध्यै निवीतम् मनुष्याणाम् निवीतमिति निवीतम् मनुष्याणाम् प्राचीनाभीतम् प्राचीनाभीतम् पितॄणाम् प्राचीनाभीतमिति प्राचीन आभीतम् पितॄणामुपवीतम् उपवीतम् देवानाम् उपवीतमित्युपवीतम् देवानामुप उपव्ययते व्ययते देवलक्ष्मम् देवलक्ष्ममेव देवलक्ष्ममिति देवलक्ष्मम् एव तत्कुरुते कुरुते तिष्ठन् तिष्ठन्ननु अन्वाः आह तिष्ठन् तिष्ठन् हि ह्याश्रुततरम् आश्रुततरम् वदति आश्रुततरमित्याश्रुततरम् वदति तिष्ठन् तिष्ठन्ननु अन्वाः आह सुवर्गस्य सुवर्गस्य लोकस्य सुवर्गस्येति सुवहागस्य लोकस्याभिजित्यै अभिजित्या आसीनः अभिजित्या इत्यभिजित्यै आसीनो यजति यजत्यस्मिन् अस्मिन्नेव एव लोके लोके प्रतितिष्ठति तिष्ठति यत् यत्क्रौञ्चम् क्रौञ्चमन्वाह अन्वाहासुरम् अन्वाहेत्यनु आह आसुरम् तत् तद्यत् यन्मन्द्रम् मन्द्रम् मानुषम् मानुषम् तत् तद्यत् यदन्तरा अन्तरा तत् तत्सदेवम् सदेवमन्तरा सदेवमिति स देवम् अन्तरानोच्यम् अनोच्यगम् सदेवत्वाय अनोच्यमित्यनु उच्यम् सदेवत्वाय विद्वागुंसः सदेवत्वायेति सदेवत्वाय विद्वागंसो वै वै पुरा श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ओम् Om Namo